चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजार्षेजप्रपरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय नाभागमहाराजवर्मणो नप्त्रे चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजार्षेजप्रपरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय अजमहाराजवर्मणः पौत्राय चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजार्षेजप्रपरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय दशरथमहाराजवर्मणः पुत्राय चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजार्षेजप्रपरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय श्रीरामचन्द्रस्वामिने साक्षात् महाविष्णुस्वरूपाय कन्यार्थिने वराय सीतादेवी प्रवरम्। चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः।